लाम्बरदरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनम् ध्याये सर्वविघ्नोपशान्तये गुरुब्रह्मा गुरुविष्णो गुरुदेवो महेश्वरः गुरु, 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 गुरु साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः गौरीदशकम्

गौरे मम्बामम्बुरुहाक्षे महमीडे प्रत्याहाराध्यानसमादिस्ते देवाजाम् नित्यं चित्ते निवृत्तिकाष्ठं कलयन्ति सत्यज्ञानानन्दमयीं तां तनुरूपां गौरे मम्बा मम्बुरुहाक्षे महमीडे गौरे मम्बा मम्बुरुहा क्षेम् अहमेडे चन्द्रापीडानन्दितमन्दस्मितवक्त्राम् चन्द्रापेडालङ्कृतनीलालकभाराम् इन्द्रोऽपेन्द्रिया दर्चित पादाम्बुजयोग्मां गौरे अम्बा मम्बुरुहा क्षेम गौरे मम्बामम्बुरोहा क्षेम् अहमीडे आदे क्षान्तामक्षरमूर्त्या विलसन्ति भूते भूते भूतकदम्ब प्रसवित्रें शब्दा ब्रह्मानन्दमयीं तां तटिदाभाम् गौरेमम्बामम्बुरोहा क्षेम् अहमीडे गौरे मम्बामम्बुरुहा क्षेम अहमीडे मूलाधाराध्युत्थितमित्यभिधिरन्ध्रम् सौरं चान्द्रं व्याप्य विहार ज्वलिताङ्गेम् येयं सूक्ष्मतोष्मतनुस्तां सुकरोपाम् गौरेमम्बामम्बुरुहा क्षेमहमीडे गौरे महमीडे, नित्यशुद्धो निष्कलये को जगदीशः साक्षी यस्य सर्गविधौ संहरणे च विश्वप्राणक्रीडनलोलां शिवपत्नी गौरे मम्बा महमीडे, गौरे मम्बामम्बुरोहाक्षेमहमीडे यस्या कुक्षौली नमकण्डं जगदण्डं भोयो भोयः प्रादुरभूत्यतीतमेव पत्या साधं तां रजता द्रौविहरन्ते गौरेमम्बामम्बुरोहाक्षेमहमीडे गौरे मम्बामम्बुरोहाक्षिमहमीडे यस्या मोतम् प्रोतमशेषं मणिमाला सोत्रे यद्वद् क्वापि चरं चाप्यचरं च तामध्यात्मा ज्ञानपदव्यागमनीयाम् गौरे मम्बा अहमीडे गौरेमम्बामम्बोरोहा क्षेम् अहमीडे नानाकारै शैक्तिकदम्बैर्भुवनानि व्याप्या सैरं क्रीडति येयं स्वयमेका कल्याणीं तां कल्पलतामानति भाजाम् गौरेमम्बामम्बोरोहा अहमीडे गौरे मम्बा मम्बुरुहा क्षेमहमीडे आशापाशा क्लेश विनाशां विदधानाम् पादम्भोज ध्यान पराणाम् पुरुषाणाम् ईशामीशादाङ्गहराम् तामभिरामाम् गौरे मम्बा मम्बुरुहा क्षेमहमीडे गौरे अहमीडे क्षेमहमीडे प्रातःकाले भावविशोद्ध प्रणिधानात् भक्त्या नित्यम् जल्पति गौरे दशकम् यः वाचाम् सिद्धिम् सम्पदमग्राम् शिव भक्तिम् तस्यावश्यम् पर्वतपुत्रे विदधाति तस्यावश्यं पर्वतपुत्रे विदधाति तस्यावश्यं पर्वतपुत्रे विदधाति